प्रियपतिग्वं हवामहे प्रियाणां त्वा प्रियपतिग्वं हवामहे निधीनां त्वा निधिपतिग्वं हवामहे वशो ममामजानि गर्भधमा त्वमजासे गर्भधम् गायतरे तृष्टुब्जगत्यानुष्टपन्त्या सह प्रियतृष्णिः काकप्सोचेभिः साम्यन्ततवा द्विपादाजाश्च दकपादास्त्रिपादाजाश्च खड्पादाः विक्षन्दाजाश्च सक्षन्दाः शोचेभिः साम्यन्ततवा सहस्तोमाः सह छन्दस आवृतः सह परमारेखायः सप्तदैव्याः पूर्वेकां पन्था मनोदस्याधीरा अन्वाले ज्योतिरेकन् तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मणिखिनो जग्ने कृण्वन्ते विदथे खुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदप्रज्ञानमुत चेतो धृतश्च ज्योतिरन्तरमृतं प्रजासो यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यद्परिगृहीतममृतेन सर्वम् येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् रेचः सामयजो गुङ्खि यस्मिन् प्रतिष्ठिता रथनाभा विद्वाराः यस्मिंश्चित्तगं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारधिरसवानिव यन्मानसीयान्नेनीयते भेसभ्यर्वाजिन इव हृदप्रतिष्ठन् यदजिरन् यविष्ठन् तन्मे मनः शिवसङ्कल्प